श्रीगुरुभ्यो नमः। मालासुधा कुम्भविबोधमुद्रा विद्याविराजत्करवारिजाताम् अपारकारुण्यसुधाम्बराशिं श्रीशारदाम्बां प्रणतोऽस्मि नित्यम्। नमस्सभ्येभ्यः। अस्माकं राजीवगान्धिपरिसरे संस्कृतोत्सवम् उपलक्ष्य आयोजितायां नाम्न्यां संगोष्ठ्यां वयं पञ्चमाधिवेशने नाम अन्तिमाधिवेशने स्मः। अस्मिन् सत्रे अस्माकं परिसरस्य वरिष्ठप्राध्यापकाः, शिक्षाशास्त्रविभागप्राध्यापकाः डाक्टर् बालाजीवर्याः सभाध्यक्षस्थानं वहन्ति। एवं साहित्यविभागाध्यक्षाः राघवेन्द्रभट्टवर्याः स्वीयवाक्यार्थं प्रस्तुवन्ति। एवमेव वेदान्तविभागप्राध्यापकाः विश्वनाथहेगडेवर्याः अपि स्वीयवाक्यार्थं प्रस्तुवन्ति। तेभ्यः सर्वेभ्योऽपि अत्र स्वागतं व्याहरामि। एवमत्र उपस्थितेभ्यः सर्वेभ्यः अध्यापकेभ्यः अपि स्वागतं व्याहृत्य सत्रस्यास्य आरम्भः क्रियते। प्रथमतः साहित्यविभागाध्यक्षाः राघवेन्द्रभट्टवर्याः स्वीयवाक्यार्थं प्रस्तुवन्ति। तेभ्यः स्वागतम्। श्रुतिशास्त्रसमग्रार्थप्रत्ययप्रेप्सुमात्मजम् अव्यादव्ययवात्सल्यवाराशिरिह शारदा। श्रुतिशास्त्रसमग्रार्थप्रत्ययप्रेप्सुमात्मजम् अव्यादव्ययवात्सल्यवाराशिः शङ्करो गुरुः। श्रीगुरुभ्यो नमः। अस्य सत्रस्य अध्यक्षान् प्रणिपत्य समवेतान् वन्दित्वा संस्कृतोत्सवस्य शुभे अवसरे सुरभाषा शास्त्रार्थसभायां कञ्चन विषयमवलम्ब्य वाक्यार्थः कर्तव्यः इति आदिष्टोऽहं गुणदोषौ बुधो गृह्णन् इत्यादि श्लोके साधारणधर्मविवेचनम् इत्यमुं विषयम् अवलम्ब्य यथामति यथा समयं यथा कालं विषयं प्रस्तोतुमिच्छामि। उपमीयते इत्युपमा। धातोरुपसर्गे भावे अङ् प्रत्ययेन उपमाशब्दः निष्पद्यते। उपमाशब्दस्य सादृश्यमित्यर्थः। सुन्दरं सादृश्यम् उपमालङ्कारः इत्युच्यते। उपमालङ्कारस्य लक्षणं विहितं श्रीमदप्पयदीक्षितेन्द्रैः कुवलयानन्दे ग्रन्थे। उपमा यत्र सादृश्य लक्ष्मीरुल्लसति द्वयोः। यत्र सादृश्यलक्ष्मीः द्वयोः उल्लसति सा उपमा इति। यत्र यस्मिन् काव्ये सादृश्यलक्ष्मीः द्वयोः उपमानोपमेयोः सादृश्यलक्ष्मीः उद्भूतसादृश्यम् अथवा व्यङ्ग्यमर्यादां विना चमत्कृति जनकं सादृश्यम् उल्लसति प्रकाशते तत्र उपमालङ्कारः इति अस्य अर्थः।
तर्हि उपमानोपमेयोः प्रकाशमानं सुन्दरं सादृश्यम् एव उपमा इति अभिप्रेतम्। उपमानम् उपमेयः साधारणधर्मः उपमावाचकः इति चतुर्भिः अंशैः उपेतः अयमलङ्कारः पूर्णः इति कथ्यते इति तु विषयोऽयं प्रसिद्धः। चतुर्षु एकस्य द्वयोः त्रयाणां चतुर्णां वा एकस्य द्वयोः त्रयाणां वा लोपे लुप्तोपमा इत्यपि। तत्र पूर्णोपमायां कुवलयानन्दे अप्पय्यदीक्षितैः एकः श्लोकः उदाहृतः। गुणदोषौ बुधो गृह्णन् इन्दुक्ष्वेडाविवेश्वरः शिरसा श्लाघते पूर्वं परं कंठे नियच्छति इति। गुणदोषौ बुधो गृह्णन् इन्दुक्ष्वेडाविवेश्वरः शिरसा श्लाघते पूर्वं परं कंठे नियच्छति। ईश्वरः इन्दुक्ष्वेडौ इव बुधः गुणदोषौ गृह्णन् पूर्वं शिरसा श्लाघते परं कंठे नियच्छति इति श्लोकस्यास्य अन्वयः। ईश्वरः इन्दुक्ष्वेडौ इव, इन्दुः चन्द्रः, क्ष्वेडः गरलम्। ईश्वरः शिवः चन्द्रं गरलञ्च यथा गृह्णन् पूर्वं शिरसा गुणदोषौ बुधो गृह्णन् इन्दुक्ष्वेडाविवेश्वरः शिरसा श्लाघते पूर्वं शिरसा श्लाघते, शिरसा श्लाघते वहति इत्यर्थः। तर्हि शिवः यथा इन्दुक्ष्वेडौ गृह्णन् पूर्वं नाम इन्दुं चन्द्रं शिरसा श्लाघते वहति परं कंठे नियच्छति, परं क्ष्वेडं गरलं कंठे नियच्छति, संस्थापयति। तथा बुधः सज्जनः गुणदोषौ गृह्णन्, गुणञ्च दोषञ्च गृह्णन् पूर्वं शिरसा श्लाघते, पूर्वं नाम गुणं शिरसा श्लाघते, श्लाघते शिरःकम्पपूर्वकम् अभिनन्दति इत्यर्थः। गुणम् अभिनन्दति, दोषञ्च परं कंठे नियच्छति, परं दोषं कंठे नियच्छति, कंठे प्रतिबध्नाति इत्यर्थः। अस्य श्लोकस्य अभिप्रायः अयमस्ति। बुधः अत्र बुधस्य स्वभावः कथ्यते। बुधः सज्जनः, सज्जनानाम् अयं स्वभावः भवति। जनानां गुणञ्च दोषञ्च ते अवगच्छन्ति, अवगत्य यथा अवगच्छन्ति तथैव प्रकाशयन्ति, अन्यान् प्रति वदन्ति इति नास्ति। गुणान् ख्यापयन्ति अन्येषां, दोषांश्च अन्तः एव क्षिपन्ति, अन्तः एव निक्षिपन्ति, स्थापयन्ति, बहिः न प्रकटयन्ति इति अयं सज्जनानां बुधानां स्वभावः इति बुधस्वभाववर्णपरकः अयं श्लोकः अत्र अप्पयदीक्षितेन्द्रैः उपमालङ्कारस्य, तत्रापि पूर्णोपमालङ्कारस्य उदाहरणत्वेन स्वीकृतः अस्ति। अत्र बुधः उपमेयः, ईश्वरः शिवः उपमानम्, इन्दुक्ष्वेडौ इव इत्यत्र इव इत्यस्ति सादृश्यवाचकः शब्दः। चतुर्थः साधारणधर्मः अपेक्षितः। कः साधारणधर्मः? साधारणधर्मश्च उपमानोपमेयोरनुगतः धर्मः साधारणधर्मः। उपमाने उपमेये च विद्यमानः कश्चन धर्मः अपेक्षितः। कः अत्र साधारणधर्मः? न कश्चित् उभयानुगतः, उपमानोपमेयानुगतः एकः धर्मः न
शङ्कायाः विवरणम्। अत्र विद्यमानः धर्मः न एकः, उपमानगतः धर्मः अन्यः, उपमेयगतः धर्मः अन्यः। कथम् इति चेत् गुणदोषौ बुधो गृह्णन् ईश्वरः इन्दुक्ष्वेडौ गृह्णन् इति अस्ति। उपमाने कः धर्मः वर्तते? ईश्वरः इन्दुक्ष्वेडौ गृह्णन्, इन्दुं गरलञ्च, चन्द्रं गरलञ्च गृह्णन्। तर्हि चन्द्रस्य गृह्णन्, ग्रहणम् इति भावे कुर्मः। चन्द्रस्य ग्रहणं पुनः गरलस्य च ग्रहणम्। एवमेव उपमेये गुणस्य दोषस्य च ग्रहणं। तत्र ग्रहणम् इत्यस्य उपमानपक्षे चन्द्रस्य ग्रहणं, चन्द्रस्य पुनः गरलस्य च ग्रहणम् इत्युक्ते उपादानं। तर्हि चन्द्रगरलयोरुपादानम् उपमाने ईश्वरे। गुणदोषयोः ग्रहणं, ग्रहणं नाम ज्ञानं, गुणं दोषञ्च जानाति बुधः, अतः गुणदोषयोः ग्रहणं नाम ज्ञानम् उपमेये बुधे वर्तते। पुनः ज्ञानपूर्वकं गुणदोषो बुधो गृह्णन् इन्दुक्ष्वेडा विवेश्वरः शिरसा श्लाघते पूर्वं परं कण्ठे नियच्छति। तर्हि ग्रहणपूर्वकं उपमाने शिवे चन्द्रस्य पुनः दोषस्य च ग्रहणं, तद्ग्रहणपूर्वकं पूर्वं कण्ठे नियच्छति, शिरसा श्लाघते, पूर्वं शिरसा श्लाघते, परं कण्ठे नियच्छति। पूर्वस्य चन्द्रस्य शिरसा श्लाघनं नाम वहनं, शिरसि वहनं, परस्य कण्ठे नियमनं, नियमनम् इत्युक्ते संस्थापनम् इत्यर्थः। तर्हि उपमानपक्षे शिवपक्षे चन्द्रगरलयोः ग्रहणपूर्वकं पूर्वस्य चन्द्रस्य शिरसा वहनं, परस्य कण्ठे गरलस्य कण्ठे संस्थापनम् इति धर्मः आगतः। ततः उपमेयपक्षे तावत् गुणदोषौ बुधो गृह्णन्, तर्हि गुणञ्च दोषञ्च बुधः गृह्णाति उपादत्ते। गुणदोषयोरुपादानम्, उपादानपूर्वकं पूर्वस्य गुणस्य शिरःकम्पपूर्वक अभिनन्दनं, शिरसा श्लाघते इत्युक्ते शिरःकम्पपूर्वक अभिनन्दनं, परस्य दोषस्य कण्ठे संस्थापनम् इति उपमेये विद्यमानः धर्मः। एवञ्च उपमाने उपमेये च धर्मः भिन्नः इति कृत्वा नायं साधारणधर्मः भवितुमर्हति। अतः साधारणधर्मस्य अभावात् कथम् अयं पूर्णोपमालङ्कारः भवितुमर्हति अस्मिन् श्लोके इति शङ्कायाः आशयः। अत्र समाधानम् इत्थं वक्तव्यं। साधारणधर्मः अनेकविधः भवति। अनुगामी साधारणधर्मः, वस्तुप्रतिवस्तुभावापन्नः साधारणधर्मः, बिम्बप्रतिबिम्बभावापन्नः साधारणधर्मः, श्लिष्टसाधारणधर्मः, समासान्तर्गतसाधारणधर्मः इति साधारणधर्मः अनेकविधः भवति। प्रकृतस्थले बिम्बप्रतिबिम्बभावापन्नः साधारणधर्मः स्वीकर्तव्यः। कथं बिम्बप्रतिबिम्बभावापन्नः? उपमानोपमेयधर्मयोः परस्परसादृश्यात् पृथक् उपादानम्, उपमानोपमेयधर्मयोः परस्परसादृश्यात् अभिन्नयोः पृथक् उपादानं बिम्बप्रतिबिम्बभावः इति कथ्यते। उपमाने उपमेये च विद्यमानः धर्मः अत्यन्तं सदृशः भवति परस्परं, किन्तु पृथक् उपात्तः भवति। पृथक् उपात्तयोः तयोः धर्मयोः
सादृश्यातिशयात् अभेदतया उपादानमेव बिम्बप्रतिबिम्बभावः इति कथ्यते। लोकेपि यथा शरीरं बिम्बं दृष्ट्वा दर्पणे प्रतिबिम्बञ्च दृष्ट्वा बिम्बप्रतिबिम्बयोः अभेदः व्यवह्रियते लोके, तद्वदत्रापि उपमाने उपमेये च भिन्नतया दृश्यमानः अपि धर्मः अत्यन्तसादृश्यात् अभिन्नतया उपपादनीयः स्वीकरणीयः इति बिम्बप्रतिबिम्बभावस्य अर्थः। तर्हि इदानीं बिम्बप्रतिबिम्बभावेन कथम् अत्र एकः धर्मः सिद्ध्यति इति अवलोकनीयं। पूर्वोक्तरीत्या उपमाने उपमेये च भिन्नवेव धर्मौ इत्युक्तवान्। यथा तत् संक्षेपतः सः धर्मः वक्तव्यश्चेत् शिरोवहनकर्मीभूतः यश्चन्द्रः, कण्ठसंस्थापनकर्मीभूतः यः क्ष्वेडः, तदुभयकर्मकम् उपादानम् इति उपमाने शिवे विद्यमानः धर्मः। उपमेये बुधे तावत् शिरःकम्पपूर्वकाभिनन्दनकर्मीभूतः यो गुणः, कण्ठप्रतिबन्धनकर्मीभूतः यः दोषः, तदुभयकर्मकं ज्ञानम् उपमेये बुधे वर्तते इति धर्मः पृथक्तया दृश्यते। अनयोः बिम्बप्रतिबिम्बभावम् आश्रित्य ऐक्यं सम्पादनीयमस्ति। कथम् इत्युक्ते अत्र उपमानज्ञानयोः पुनः अभेदाध्यवसानेन च बिम्बप्रतिबिम्बभावः अभेदाध्यवसानमूलकः वर्तते इति कृत्वा अत्र अभेदाध्यवसानस्य अपि विवरणम् एवं स्वीकरणीयम्। उपादानं पुनः ज्ञानम् इति विवृतं। गृह्णन् इति शब्दस्य ग्रहणं नाम उपादानम् इति उपमानपक्षे, ज्ञानम् इति उपमेयपक्षे अर्थः विवृतः अस्ति। अतः उभयविधः अपि अर्थः एकेन गृह्णन् इति शब्देन आगतः वर्तते। एवमेव पूर्वं शिरसा श्लाघते इत्यत्रापि श्लाघते इति एकेनैव शब्देन वहनं पुनः शिरःकम्पपूर्व अभिनन्दनं, वहनम् अभिनन्दनम् इति अर्थद्वयमपि श्लाघनरूपेण एकेन शब्देन आगतः। किञ्च परं कण्ठे नियच्छति इत्यत्रापि नियच्छति इति एकेन शब्देन संस्थापनम् इति एकः अर्थः, पुनः प्रतिबन्धनम् इति अपरः अर्थः, अर्थद्वयमपि एकेन शब्देन अत्र लभ्यते इति कृत्वा द्वयोरपि प्रत्येकं द्वयोः अर्थयोः अपि एकशब्दप्रतिपाद्यत्वात् अभेदाद्यवसायमूलकतया अत्र बिम्बप्रतिबिम्बभावे स्वीकृते सति धर्मः इत्थं निरूपणीयः भवति। शिरोवहनाभिन्न शिरःकम्पपूर्वकाभिनन्दन कर्मीभूतः यः चन्द्राभिन्नो गुणः, कण्ठसंस्थापनाभिन्न कण्ठप्रतिबन्धनकर्मीभूतः यः क्ष्वेडाभिन्नो दोषः, तदुभयकर्मकम् उपादानाभिन्नं ज्ञानम् इति धर्मः स्वीकरणीयः भवति। कथं शिरोवहनाभिन्न शिरःकम्पपूर्वकाभिनन्दनकर्मीभूतः यः क्ष्वेडाभिन्नो यः चन्द्राभिन्नो गुणः, पुनः कण्ठसंस्थापनाभिन्न कण्ठप्रतिबन्धनकर्मीभूतः यः क्ष्वेडाभिन्नो दोषः, तदु उभयकर्मकम्
ज्ञानं येषु अपि स्थलेषु अभेदमूलक प्रतिबिम्बभावेन अभेदे स्वीकृते सति अयं धर्मः सिद्ध्यति। एवञ्च यः साधारणधर्मः अत्र नोपपद्यते इति शङ्का कृता आसीत्, तस्याः समाधानम् इत्थं लभ्यते। चतुर्णामपि उपमानादीनाम् अत्र सत्वात् श्लोके पूर्णोपमा सङ्गच्छते इति एतावदेव उक्त्वा विरमामि। गुणदोषौ इत्यादि श्लोके साधारणधर्मविवेचनम् इति विषयमधिकृत्य अप्पय्यदीक्षितेन्द्रैः विरचित कुवलयानन्दे उदाहरणं स्वीकृत्य सम्यक् प्रतिपादितवन्तः हृद्यं व्याख्यानं राघवेन्द्रभट्टवर्याणां तेभ्यः हार्दं धन्यवादं समर्पयामि। अग्रे वेदान्तविभागप्राध्यापकाः विश्वनाथ हेगडेवर्याः स्वीय वाक्यार्थं प्रस्तुवन्ति, तेभ्यः स्वागतम्। अध्यासलक्षणम् इति अमुं विचारं यथामति निरूपयितुमीहे। तत्र तो ब्रह्मजिज्ञासा इति सूत्रं विरचि। तस्य अयमर्थः अतः तत्सम्पत्तेरेव हेतोः जिज्ञासा कर्तव्या इति। कर्तव्या इति प्रवृत्त्यर्थम्। किन्तु जिज्ञासापदस्य प्रकृतिप्रत्ययार्थयोः ज्ञानेच्छयोः क्रियाविषयत्वाभावात् प्रकृत्यर्थस्य अजहल्लक्षणया फलीभूतं ज्ञानं प्रत्ययार्थस्य जहल्लक्षणया इच्छासाध्यः विचारः लक्ष्यते। तथा च भाष्यकारः किं विषयं किं प्रयोजनं च विचारं विधत्ते इति जिज्ञासायाम् अयमात्मा ब्रह्म इत्यादि श्रुतेः ब्रह्मात्मैक्यमेव विषयः ब्रह्मज्ञानमेव फलम् इति। किन्तु ब्रह्मज्ञानस्य स्वतः फलत्व अयोगात् सकल अनर्थनिवर्तकत्वेनैव तस्य फलत्वं वक्तव्यम्। अनर्थश्च केवलं नरकपातादिमात्रं न, तत्रापि भोक्तृत्वस्यैव तस्य हेतुत्वात्। तथा च तच्च भोक्तृत्वं शरीरादि अभिमान प्रयुक्त कर्तृत्वपूर्वकम्। इत्थं प्रमातृत्व कर्तृत्व भोक्तृत्वादि सकलमपि अनर्थहेतुत्वादेव अनर्थशब्देन कथ्यते। एतेषां प्रमातृत्वादिरूप एतस्य प्रमातृत्वादिरूपस्य बन्धस्य निवर्तकत्वेनैव ब्रह्मज्ञानस्य फलत्वं वक्तव्यम्। तथा च संसारः एतादृशबन्धरूपः संसारः निवर्तते इति सिद्धम्। तथा च श्रुतिः तरति शोकमात्मवित् इति। तथा च संसारः निवर्तते इति जातम्। निवर्तमानश्च संसारः स्वस्य अध्यस्तत्वं सूचयति। तथा च संसारस्य अध्यस्तत्वनिरूपणार्थमेव भाष्यकारैः आदौ अध्यासभाष्यं विरचि। तत्र
युष्मदस्मत्प्रत्ययगोचरयोः विषयविषयिणोः इत्यारभ्य मिथ्याभवितुं युक्तम् इति पर्यन्तं विषयविषयिणोः तमःप्रकाशवद् विरुद्धस्वभावयोः आत्मानात्मनोः अत्यन्तभिन्नयोः कथञ्चिदपि अध्यासः न सम्भवति इति पूर्वपक्षं प्रस्तुत्य तथापि इत्यनेन सिद्धान्तः प्रादर्शि। तथापि अन्योन्यस्मिन् अन्योन्यात्मकताम् अन्योन्यधर्मांश्च अध्यस्य अत्यन्तविविक्तयोः धर्मधर्मिणोः मिथ्याज्ञाननिमित्तः सत्यानृते मिथुनीकृत्य अहमिदं ममेदमिति नैसर्गिकोऽयं लोकव्यवहारः इति। यद्यपि अत्यन्तभिन्नयोः आत्मानात्मनोः कथञ्चिदपि इतरेतरात्मत्वं भवितुं नार्हति, तथापि आत्मानात्मनोः भेदज्ञान अग्रहनिमित्तः मिथ्याज्ञानरूपः अध्यासः सम्भवति इति असम्भवशङ्कां निवार्य कोऽयमध्यासो नाम इति लक्षणजिज्ञासायां भाष्यकारेरुक्तं स्मृतिरूपः परत्रपूर्वदृष्टावभासः इति। अस्मिन् लक्षणे भामतीकाराणां किञ्च रत्नप्रभाकाराणां च कश्चन निरूपणे भेदः वर्तते। तत्रादौ भामतीकाराणां पक्षं पश्यामः। स्मृतिरूपः परत्रपूर्वदृष्टावभासः इत्यस्मिन् लक्षणे अवभासः इत्येकमेव पदं संक्षिप्तलक्षणं भवितुमर्हति इति भामतीकाराः। अस्मिन् संक्षिप्तलक्षणे अवयवार्थः परिगृह्यते। अवपूरकभासतेर्धातोः घञ् प्रत्यये कृते सति निष्पन्नः अयं शब्दः। तत्र धातोः प्रकाशः इत्यर्थः, उपसर्गश्च द्योतकः। तथा च यदि भावे घञ् प्रत्ययः क्रियते तर्हि प्रकाशः ज्ञानं वा अर्थः, कर्मणि घञ् प्रत्ययः क्रियते चेत् प्रकाश्यं ज्ञेयं वा अर्थः। तथा च ज्ञानाध्यासः अर्थाध्यासः उभयमपि अत्र सङ्गृहीतं भवति। ज्ञानाध्यासः नाम शुक्तिज्ञाने रजतज्ञानस्य आरोपः, अर्थाध्यासो नाम शुक्तौ विषये रजतरूपविषयस्य आरोपः इति भेदः। भामतीकारेस्तु अवभासशब्दस्य अवसन्नो वा अवमतो वा भासः अवभासः इति व्याख्यातम्। तत्र अवसन्नः भासः अवभासः इति प्रथमपक्षः। अवसादः नाम अत्र बाधकज्ञानोदयानन्तरं भ्रमवृत्त्यन्तरोत्पत्तिप्रतिबन्धरूपः भ्रमज्ञानोच्छेदः विवक्षितः। तथा च यदा शुक्तौ इदं रजतमिति भ्रमज्ञानम् उत्पद्यते, अनन्तरं नेदं रजतं किन्तु शुक्तिः इति बाधकज्ञानोदयानन्तरं पुनः तत्र रजतज्ञानं न उत्पद्यते। अयमेव अत्र अवसादशब्देन कथितः। किन्तु पीतशङ्कः इत्यादिस्थले तु बाधकज्ञानस्य सत्त्वेपि शङ्खे पीतत्वं दृश्यते। अर्थात् शङ्कः श्वेतः न तु पीतः इति बाधकज्ञानं वर्तते चेदपि तत्र पीतशङ्कः इति भ्रमज्ञानम् उत्पद्यते एव। अतः द्वितीयः पक्षः उक्तः अवमतो वा भासः अवभासः इति। भासस्य अवमानं नाम अत्र यौक्तिकतिरस्कारः। तथा च बाधकज्ञानोदयानन्तरमपि कदाचित् भ्रमवृत्तिः पुनः उत्पत्तुं शक्या, तथापि तत्पूर्ववत् इच्छाप्रवृत्त्यादिकं न जनयति। तथा च इच्छाप्रवृत्त्यादि अजनकत्वमेव अत्र अवमानशब्देन कथितम्। तथा च शुक्तौ पुनः रजत नाम बाधकज्ञानोदयानन्तरमपि यदि पुनः रजतं दृश्यते तथापि तत्र पूर्ववत् इच्छाप्रवृत्त्यादिकं न जायते। तथैव सर्पस्थलेपि तत्र रज्जौ यदि सर्पः पुनः अपि दृश्यते चेदपि पूर्ववत् तद्भयकम्पादिकं न जनयति। इत्येवं रूपेण इदं लक्षणं तत्र शुक्तिरजतज्ञाने पीतशङ्खादिस्थलेपि सङ्गतम् इति। अनेन अध्यासो नाम मिथ्याज्ञानम् इत्युक्तं भवति। ज्ञानस्य मिथ्यात्वे तज्ज्ञेयस्यापि मिथ्यात्वं सिद्धमेव। यद्यपि अस्मिन् लक्षणे अतिव्याप्ति अव्याप्त्यादयः दोषाः न सन्ति, तथापि सन्ति अन्ये केचन दोषाः। तथा च तत्र विशेषाभावे रूढिर्योगमपहरति इति न्यायेन रूढार्थेन यौगिकार्थः बाध्यते। अत्र अवभासशब्दस्य रूढार्थः भवति ज्ञानमिति, तच्च ज्ञानं प्रमाभ्रमसाधारणं। तदुक्तं भामतीकारैः अवभासपदञ्च समीचीनेऽपि प्रत्यये प्रसिद्धं यथा नीलस्य अवभासः इत्यादि। अतः इदं लक्षणं न समीचीनं।
किञ्च लक्षणेन यथा स्वाभिमतवस्तुनः सिद्धिः प्रदर्शनीया तद्वदेव पराभिमतवस्तुनः निराकरणमपि कर्तव्यम्। यद्यपि अवभासशब्देनैव ज्ञानस्य ज्ञेयस्य च मिथ्यात्वम् उक्तं भवति चेदपि ख्यात्यन्तराणां निराकरणं कृतं न भवति इत्यतः भाष्यकारिः विस्तृतं लक्षणमुक्तम् इति भामतीकाराः। तथा च लक्षणं विस्तृतं लक्षणं स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति। अस्मिन् विस्तृतलक्षणे पूर्वदृष्टावभासः इत्यस्ति। पूर्वदृष्टस्य अवभासः पूर्वदृष्टावभासः। पूर्वं दृष्टं पूर्वदृष्टम्, अत्र दृष्टम् इत्यत्र भावे कर्मणि वा क्तप्रत्ययः वर्तते। तथा च पूर्वदर्शनस्य इव दर्शनस्य अवभासः अथवा पूर्वदृष्टवस्तुनः इव वस्तुनः अवभासः पूर्वदृष्टावभासः इति। येन पुरुषेण यः अर्थः पूर्वं न दृष्टः नानुभूतो वा तद्विषयक आरोपोऽपि तेन कर्तुं न शक्यः। येन पूर्वं सर्पः कदापि न दृष्टः न ज्ञातो वा तेन रज्जौ तत्र सर्पस्य आरोपमपि कर्तुं न शक्यते। कदापि तस्य सर्पविषयक अध्यासः न भवति। अतः यत्र अध्यासः भवति, यद्विषयकः अध्यासः भवति तद्विषयकः पूर्वानुभवः तस्य अपेक्षते। तथा च आरोपणीयस्य पदार्थस्य पूर्वानुभवः अत्यन्तम् अपेक्षितः। तत्सूचनाय अत्र पूर्वदृष्ट इति पदम् उपात्तम्। इदानीं शङ्का, तर्हि इदानीं लक्षणं पूर्वदृष्टावभासः इति। एतावन्मात्रमेव उच्यते चेत् तत्र अन्यथाख्यातिवादिमतेपि इदं लक्षणं गच्छति इति शङ्का। कथं? पूर्वदृष्टम् आपणे रजतं पूर्वं दृष्टं तस्य अवभासः अत्र भवति इति। अत्र उच्यते अन्यथाख्याति मतस्य अत्र प्रवेशः नास्ति। यतः अस्माभिः अनिर्वचनीयख्यातिः स्वीक्रियते। तन्नाम इदं रजतम् इत्यत्र रजतस्य अधिष्ठानं भवति शुक्तिः। सा शुक्तिः अंशतः ज्ञायते, अंशतः न ज्ञायते। येन अंशेन ज्ञायते सः अंशः सामान्यांशः, येन अंशेन न ज्ञायते सः अंशः विशेषांशः इति कथ्यते। शुक्तिविषयक सामान्य ज्ञानं वर्तते, विशेषज्ञानं नास्ति। अतः यः पदार्थः सामान्ये ज्ञाते सति विशेषेण अज्ञाते सत्येव तस्मिन् कस्यचन पदार्थस्य अवभासः भवति। अत्र शुक्तेः सामान्यज्ञानं नाम इदं त्वं चाकचिक्यादिकं, विशेषज्ञानं नाम शुक्तित्वं नीलपृष्ठत्वादिकञ्च। अतः अत्र इदं त्वं किञ्च तत्र चाकचिक्यादि रजतसादृशं ज्ञातं। तज्ज्ञाते सति तस्य पुरुषस्य पूर्वानुभूतरजतसंस्कारः उद्भूतो भवति। तेन संस्कारेण तत्र अभिनवं रजतं किञ्चित् उत्पद्यते, तच्च अनिर्वचनीयं। तत् कथमिति उच्यते, यदुत्पन्नं तत्र रजतं तत् न सत्, यतः नेदं रजतमिति ज्ञानेन बाध्यमानत्वात्, नापि असत् ज्ञाने भासमानत्वात्, इदं रजतम् इति ज्ञाने भासमानत्वात्, नापि सदसत् परस्परविरुद्धधर्मत्वात्। अतः सदसद्भ्याम् अनिर्वचनीयं किञ्चित् नूतनं रजतम् उत्पद्यते इत्युच्यते। तत्तु पूर्वदृष्ट इति शब्देनैव सूचितं, यतः तत्र पूर्वदर्शनसंस्कारमात्रम् अत्र अध्यासोपयोगी इत्युच्यते, न तु पूर्वदृष्टवस्तु। अन्यथा ख्यातिवादिमते तु पूर्वदृष्टवस्तु एव अत्र आरोप्यते, अत्र दृश्यते इति। अनिर्वचनीयख्यातिवादिमते तु तत् पूर्वदर्शनसंस्कारजनित यत् नूतनं वस्तु तदेव अत्र भासते। अतः पूर्वदृष्ट अवभासः इत्यस्य इत्थं व्याख्यानम्। अत्र प्रश्नद्वयं। पूर्वदृष्ट अवभासः इत्युक्ते तत्र पूर्वदृष्टमित्यस्ति, तर्हि पूर्वदृष्टस्य वस्तुनः सत्ता अपेक्षते वा, अथवा तेन वस्तुना सत्त्वेन भाव्यं वा, अथवा यथा कथञ्चित् भवति वा, मिथ्यात्वेनापि भवति वा। किञ्च पूर्वदर्शनं यदस्ति तत् प्रमा एव भवेदिति नियमो अस्ति वा, अथवा कथञ्चित् भवितुमर्हति वा इति। तत्र उभयत्र उच्यते पूर्वदृष्टवस्तुनः सत्त्वं नापेक्षितं। तद् मिथ्या भवति चेदपि तस्य पदार्थस्य संस्कारमात्रम् अपेक्षते। एवमेव प्रमापि भवेदिति नास्ति नियमः। पूर्वदर्शनं यद्वर्तते तत् प्रमा एव भवेदिति नास्ति नियमः। तत् भ्रमः अपि भवितुमर्हति, यथा कथञ्चित् तस्य वस्तुनः संस्कारमात्रम् अपेक्षते, तावन्मात्रेण तत्र अवभासः भवितुमर्हति इति। तत्रैव पुनः आशङ्का, पीतशङ्कः इत्यत्र तु येन पुरुषेण कदापि पीतत्वं न दृष्टं नानुभूतञ्च तस्य कृतेपि इदानीं तत्र शङ्कः पीतः इति ज्ञानं भवति। तत्र कथम् इति चेत् तत्र परिमलकारेरुक्तं, यत्र येन पुरुषेण
नाम यः पदार्थः अथवा यः विषयः पूर्वं नानुभूतः तद्विषयकः अध्यासः भवति चेत् तत्र पूर्वजन्मनि यः अनुभवः प्राप्तः तज्जनितसंस्कारः अनुमातव्यः इति परिमलकारेरुक्तं। तथा च तत्र अत्र अस्मिन् लक्षणे न दोषः इति। तथापि तत्र इतोपि उक्तं परत्र इति द्वितीयं दलं परत्र पूर्वदृष्टावभासः। परत्र इत्युक्ते पूर्वदृष्टवस्तुनः देशः यः वर्तते तद् भिन्नदेशः इत्यर्थः। किञ्च इदं दलं तत्र निरधिष्ठानभ्रमवादिनः ये सन्ति तेषां निराकरणार्थं, यतः तत्र बौद्धाः अधिष्ठानं किञ्चित् अनवलम्ब्यैव अध्यासः भवति इति ते स्वीकुर्वन्ति। अतः तन्मतनिराकरणाय परत्र इत्युक्तं। तथा च कस्मिंश्चित् अधिष्ठाने एव अवभासः पूर्वदृष्टस्य इत्यर्थः। तथा च भामतीकारैस्तु केवलं साधिष्ठानकभ्रमः एव अत्र न विवक्षितः, अपि तु तस्य अधिष्ठानस्य सत्यत्वमपि विवक्षितं। तथा च सत्यभूते अधिष्ठाने पूर्वदृष्टस्य अवभासः। तथा च अधिष्ठानं सत्यं, सत्यं नाम तत्र यदारोप्यते तदपेक्षया सत्यमित्यर्थः। आरोपणीयस्य पदार्थस्य पूर्वदृष्टशब्देनैव मिथ्यात्वम् उक्तम्, आरोपणीयतया एव तस्य मिथ्यात्वं। तथा च सत्ये अधिष्ठाने मिथ्याभूतस्य अनृतभूतस्य पदार्थस्य अवभासः। तथा च सत्यानृतमिथुनीकरणरूपः यः अध्यासः तत्र भाष्यकारैः विवक्षितः उक्तश्च सः अत्र सङ्गृहीतो भवति। तथा च सत्ये अधिष्ठाने अनृतस्य आरोपः इति अध्यासस्य लक्षणमिति। अस्यामवस्थायां परत्र पूर्वदृष्टावभासः इति लक्षणं जातम्। एतावन्मात्रमेव उच्यते चेत् प्रत्यभिज्ञायाम् अतिव्याप्ति। यतः परत्र पाटलीपुत्रे दृष्टस्य देवदत्तस्य पूर्वदृष्टस्य अवभासः परत्र अवभासः इत्युच्यते। पूर्वदृष्टस्य पाटलीपुत्रे दृष्टस्य देवदत्तस्य परत्र मायुष्मत्याम् अवभासः, किन्तु सः प्रत्ययः समीचीनः, अतः अध्यासलक्षणं तत्र अतिव्याप्तम् इति शङ्का। अत एव उच्यते तत्र स्मृतिरूपः इति तद्दलं निविष्टं। स्मृतिरूपः इत्यनेन असन्निहितत्वम् उच्यते। प्रत्यभिज्ञा तु सन्निहितविषयिणी भवति, अतः असन्निहित विषयकस्य पूर्वदृष्टस्य परत्र अवभासः इति इदानीं लक्षणम्। अत्र एतावन्मात्रमेव उच्यते, एवमेव उच्यते तत्र स्मृतिरूपः इत्यत्र स्मृतेः रूपमिव रूपम् इति स्वीकृतं, न तु अत्र संस्कार जन्यं ज्ञानं यत् इत्युच्यते तल्लक्षणम् अत्र न स्वीक्रियते। स्मृतेः रूपमिव रूपमस्य इति तत्र विग्रहः कृतः। तथा च तत्र किं सादृश्यम् इति चेत् असन्निहितत्वमेव सादृश्यं। यथा स्मृतिः असन्निहितविषयिणी भवति तद्वदेव इत्यर्थः। तथा च असन्निहितविषयस्य इत्युक्तम्। एतावन्मात्रमेव उच्यते चेत् तत्र किं भवति, पुनः अन्यथा ख्यातिवादिमते तत्र अतिव्याप्तिः भवति। कथं तत्र आपणस्थरजतम् असन्निहितमेव तत्पूर्वदृष्टमपि परत्र अन्यत्र अवभासते इति उक्तं भवति। अतः कल्पतरुकारैः अत्र परिष्कारः कृतः पारमार्थिकत्वेन रूपेण असन्निहितत्वम् इति। तथा च अस्माभिः अत्र अधिष्ठाने नाम यः आरोप्यते पदार्थः सः नास्ति इत्युच्यते, न तु अन्यत्र सत्ता तस्य स्वीक्रियते। अन्यथा ख्यातिवादिमते तु अन्यत्र तस्य सत्ता स्वीक्रियते। अस्माभिस्तु कुत्रापि तस्य सत्ता एव न स्वीक्रियते, अर्थात् पारमार्थिकत्वेन रूपेण अत्र अवर्तमानत्वम् अथवा असन्निहितत्वम् इति स्वीक्रियते। तथापि इदं तु लक्षणं समीचीनं, किन्तु कुत्र समीचीनं कुत्र एतत् सङ्गतम् इत्युक्ते आत्मनि अनात्मनः अध्यासः यत्र भवति तत्र इदं लक्षणं युज्यते, किन्तु अनात्मनि आत्मनः अध्यासे तु इदं लक्षणं न युज्यते। कुतः? यतः अनात्मा अधिष्ठानमिदानीं यदा अनात्मनि आत्मनः अध्यासः भवति, अधिष्ठानस्य सत्यत्वं पूर्वमुक्तं परत्र इति शब्देन, किञ्च शरीरं तु अनात्मा वर्तते, असत्यं च वर्तते, अनृतं वर्तते। तथा च अनृते सत्यस्य आरोपः इति यत्र उच्यते नाम भवति तत्र इदं लक्षणं न युज्यते। अतः परिमलकारे इतोपि परिष्कारः कृतः अधिष्ठान असमसत्ताकस्य अवभासः इति। तथा च अधिष्ठान समसत्ताकत्वं न भवेत्, असमसत्ताकत्वं भवेत्। शरीरं तु अनृतं, तथा च शरीरस्य व्यावहारिकी सत्ता, तत्र आत्मनः यदि बुद्धिः क्रियते अथवा आत्मा आरोप्यते तत्र आत्मनः सत्ता पारमार्थिकी सत्ता, तथा च असमसत्ताकत्वम् आगतम्, अतः दोषो नास्ति इति परिमलकारैः परिष्कारः कृतः। वस्तुतः कल्पतरुकारैस्तु
पारमार्थिकत्वेन रूपेण असन्निहितत्वमेव इष्टं तथा च पारमार्थिकत्वेन असन्निहितस्य अवभासः इत्येतावन्मात्रमेव तेषां मते लक्षणं तथा च परत्र पूर्वदृष्ट इति शब्दयोः केवलं ख्यात्यन्तराणां निराकरणार्थमेव न तु लक्षणघटिततया स्वीक्रियते तथा च तर्हि एतेन सत्ख्यातिवादिनां सर्वेषां निराकरणं कृतं भवति सत्ख्यातिवादिनः नाम अत्र यद्यपि ख्यातिपञ्चकं स्वीक्रियते आत्मख्यातिरसत्ख्यातिः अख्यातिः ख्यातिरन्यथा तथा अनिर्वचनीयख्यातिः इत्येतत् ख्यातिपञ्चकमिति एतदेव ख्यातिपञ्चकं वयं चतुर्धा पुनः विभक्तुं शक्नुमः कथमित्युक्ते सत्ख्यातिवादिनः असत्ख्यातिवादिनः सदसत्ख्यातिवादिनः अनिर्वचनीयख्यातिवादिनः इति तत्र सत्ख्यातिवादिनः भवन्ति आत्मख्यातिवादिनः विज्ञानवादिनः ते तु तत्र ज्ञाने पदार्थस्य सत्त्वं स्वीकुर्वन्ति नाम यद् आरोप्यते तस्य सत्त्वं स्वीकुर्वन्ति किञ्च तत्र अन्यथा ख्यातिवादिनः देशान्तरे तस्य पदार्थस्य सत्त्वं स्वीकुर्वन्ति अख्यातिवादिनः अपि तत्र सत्ख्यातिवादिनः एव यतः तेपि तत् यद् रजतं तत् स्मृतिविषयमिति वदन्ति ते स्मृतिविषयः इति वदन्ति तथा च तस्यापि देशान्तरे तैः सत्त्वं स्वीक्रियते एव किञ्च रामानुजीयाः अपि पुरोवर्तिपदार्थे एव तैः सत्त्वं स्वीक्रियते इति कृत्वा एते सर्वेपि पारमार्थिकरूपेण असन्निहितत्वम् इति तत्र इत्यनेन लक्षणेन तेषां निराकरणं कृतं भवति यतः तैः सत्त्वं स्वीक्रियते तस्य आरोप्यपदार्थस्य अतः तेषां निराकरणं कृतं भवति अनन्तरं परत्र इति दलेन असत्ख्यातिवादः निराकृतो भवति यतः ते तु निरधिष्ठानभ्रमं स्वीकुर्वन्ति परत्रशब्देन अधिष्ठानस्य सत्यत्वं विवक्षितम् इति किञ्च अत्र सदसत्ख्यातिवादिस्तु न भवति विरुद्धत्वात् इति अतः अनिर्वचनीयख्यातिरेव वस्तुतः योग्या तदेव अनेन लक्षणेन वक्तुं शक्यते इति भामतीकाराणाम् अनुयायिनां पक्षः रत्नप्रभाकारैस्तु इदमेव लक्षणं किञ्चित् भिन्नतया व्याख्यायते तेषां मते तु परत्र अवभासः इत्येव लक्षणं प्रथमं स्वीक्रियते अवभासः नाम अवभास्यते इत्यवभासः ऋताद्यर्थः परत्र इत्युक्ते स्वात्यन्ताभावति इत्यर्थः यः पदार्थः यत्र नास्ति तत्र इत्यर्थः तथा च स्व अत्यन्ताभावति अवभास्यत्वम् इति इदानीं लक्षणम् एतावन्मात्रमेव उच्यते चेत् तत्र कपिसंयोगे अतिव्याप्तिः यतः तत्र मूलावच्छेदेन स्व अत्यन्ताभावति अवभास्यत्वम् अग्रावच्छेदेन भासः इति तथा च तत्र अतिव्याप्तिः तद्वारणाय एकावच्छेदेन इति दलं निविष्टम् नाम येन अवच्छेदेन यत्र अत्यन्ताभावो वर्तते तेन एव अवच्छेदेन तस्य भासः इति तथा च एकावच्छेदेन स्व अत्यन्ताभावति अवभास्यत्वम् इति इदानीं लक्षणं जातं तथापि तत्र अतिव्याप्तिर्वर्तते पूर्वं भूतले यत्र भूतले घटो नास्ति इदानीं घटः आनीतः तस्मिन् घटे अतिव्याप्तिः यतः स्व अत्यन्ताभावति भूतले अवभास्यत्वं घटस्य वर्तते तथा च तस्मिन् घटे इदानीमानीते घटे अतिव्याप्तिः इति तद्वारणाय स्वसंसृज्यमाने इति दलं निविष्टं स्वसंसृज्यमाने नाम यस्मिन् काले यस्य अत्यन्ताभावो वर्तते तत्कालावच्छेदेनैव तस्य अत्यन्ताभावः नाम अवभासः भवेदिति तथा च एकावच्छेदेन स्वसंसृज्यमाने स्वात्यन्ताभावति अवभास्यत्वम् इति रत्नप्रभाकारैः अध्यासलक्षणं परिष्कृतम् इति भामतीकाराणां पक्षे रत्नप्रभाकाराणां च पक्षे अध्यासस्य लक्षणम् उक्त्वा विस्तराद् विरमामि धन्यवादः स्मृतिरूपः परत्र पूर्व अवभासः इति अध्यासलक्षणस्य विषयं भामती व्याख्यानरीत्या एवं रत्नप्रभा व्याख्यानरीत्या च सम्यक् प्रतिपादितवन्तः डॉक्टर विश्वनाथ हेगडेवर्याः तेभ्यः हार्दं धन्यवादं समर्पयामि अधुना शिक्षाशास्त्रविभाग वरिष्ठप्राध्यापकाः डॉक्टर रामचंद्र बालाजीवर्याः पर्यवेक्षकभाषणं स्वीय व्याख्यानञ्च करिष्यन्ति तेभ्यः स्वागतं व्याहरामि
सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियङ्कापि कल्याणमूर्तिः। नमस्सभायै। अस्मिन् सत्रे उभयोः वाक्यार्थः जातः। प्रथमतया डॉक्टर राघवेंद्र भट्टवर्याः उपमालक्षणं तत्र प्रसिद्धम् उदाहरणं वर्तते। अप्पय्य दीक्षितानां कुवलयानन्दग्रन्थे गुणदोषो बुधगृह्णन् इति इत्यादि उदाहरणं वर्तते। तत्र पूर्णोपमा कथं सङ्गच्छते इति तत्र विशिष्य साधारणधर्मः कथम् उभयोः बुधस्य शिवस्य च उभयोः साधारणधर्मः कथं वर्तते इति सम्यक् तत्र शङ्कां कृत्वा सम्यक् प्रतिपादितवन्तः, सिद्धान्तमपि उक्तवन्तः। अनन्तरं द्वितीयं डॉक्टर विश्वनाथ हेग्डेवर्याः अध्यासलक्षणं स्मृतिरूपः परत्र पुरोदृष्टाभासः इत्यत्र लक्षणं स्वीकृत्य अध्यासः ज्ञानाध्यासः अर्धाध्यासः इति द्विविधं भवति। तत्र विशिष्य एतैः भामतीकाराणां तत्र एतैः अङ्गीकृतरीत्या अनिर्वचनाख्यातिः कथम् एतैः अङ्गीकृतं वर्तते तद्विषये, एवं रत्नप्रभाकाराणां च मतं स्वीकृत्य उभयोः मते लक्षणं सम्यक् प्रतिपादितवन्तः। अधुना मम विषये अहं प्रवृत्तो भवामि। पूर्वपक्षीय व्याप्तिलक्षणानि प्रसिद्धानि वर्तन्ते। न तावद् अव्यभिचरितत्वमिति आरभ्य चिन्तामणिकारैः, न तावत् साध्याभावदवृत्तित्वम्, इदं वाक्यं ज्ञेयत्वादित्यत्र साध्याभावस्य प्रसिद्धत्वात् तत्र पञ्चलक्षणानि तिरस्कृतानि वर्तन्ते। तिरस्कृत्य सिद्धान्तलक्षणम् उक्तं। मध्ये सौन्दर्यमत अनुयायिनः व्यतिकरणधर्मावच्छिन्न अभावं स्वीकृत्य चतुर्दशलक्षणानि उक्तवन्तः। तत् व्यतिकरणमिति प्रसिद्धग्रन्थः वर्तते। तस्य चतुर्दशलक्षणी इत्यपि नामान्तरं वर्तते। तत्र प्रथमस्वलक्षणं वक्तुमहम् उपक्रमे। लक्षणं तु एवं वर्तते। यत्सामानाधिकरणाः साध्यतावच्छेदकावच्छिन्न व्यापकतावच्छेदिताकाः यावन्तो अभावाः प्रतियोगिसमानाधिकरणाः तत्त्वम् इति लक्षणम्। अत्र यत्समानाधिकरण साध्यव्यापकतावच्छेदक यावदभावे प्रतियोगिसमानाधिकरणे विधीयते। यत्पदं हेतुपरम्। एवञ्च हेत्वधिकरणवृत्तयः साध्यतावच्छेदिकावच्छिन्नस्य व्यापकतावच्छेदिका या प्रतियोगिता निरूपकाः यावन्तो अभावाः प्रतियोगिकरणवृत्तयः तत्त्वं व्याप्तिः लक्षणं सङ्गच्छते। अत्र वन्यमान् धूमाच लक्षणं सम्यक् क्रियते। यत्पदेन हेतुर्ग्राह्यं। हेतुः धूमः, धूमादिकरणं पर्वतादिकं तद्वृत्तयः यावन्तो अभावाः एवं ते च साध्यतावच्छेदकावच्छिन्न व्यापदाभिताकाः अपि भवन्ति। साध्यतावच्छेदकं वन्यत्वावच्छिन्नादिकरणं पर्वतादिकं भवति। तद्वृत्तिः यः अत्यन्ताभावः इत्युक्तौ वन्यभावप्रतियोगितावान्नाच्यभावः नैव आयाति। वन्यभावे प्रतियोगितावतः वन्येः तत्र संयोगसम्बन्धेन विद्यमानत्वात्, किन्तु घटाभावे प्रतियोगितावान्नाच्यभावः आयाति। एवञ्च प्रतियोगिता अनवच्छप्रतियोगिताकाः यावन्तो अभावः इत्युक्तौ घटत्वन्यभावः समाहिते वाच्यत्व इत्यादयः भावः भवन्ति। तेषां प्रतियोगिसामानाधिकरण्यं मन्यधिकरणे पर्वते घटत्वन्यभावः व्यतिकरणधर्मावच्छिन्नः वा केवलान्ययुक्तः सर्वत्र वर्तते संलक्षणत्वेन सम्भवति। पर्वतो धूमान् वन्य इत्यत्र नातिव्याप्तिः भवति। हेतुः वन्यधिकरणे अयोगोलकं, वन्यधिकरणे अयोगोलकं भवति।
तद्वृत्तः यत्र यावदभावेषु धूमसामान्यभावलक्षणघटकः भवति, साध्याभावलक्षणघटकः भवति, तस्य प्रतियोगिसामान्यकरणं नास्ति इति नातिव्याप्तिः। इदं वाक्यं ज्ञेयत्वादित्यत्र ज्ञेयत्वादिकरणं घटपटादिकं भवति जगद्धर्मं, तत्र तद्वृत्तयः यावन्तः अभावः इत्युक्तौ सम्मायितया वाच्यत्वाभावः। साध्यं वाच्यत्वं, साध्यतावच्छेदं वाच्यत्वत्वं, वाच्यत्वत्वावच्छिन्नाधिकरणं घटपटादिकं भवति। तद्वृत्तिः यः अच्यन्ताभावः इत्युक्तौ वाच्यत्वाभावरहितावानच्छभावः नैव आयाति, वाच्यत्वसत्त्वात्। एवञ्च प्रतिदित अनवच्छविदिताकः यावन्तभावः सम्मायितवाच्यत्वाभावः भवति, तस्य प्रतियोगिसामानाधिकरण्य वाच्यत्वादिकरणे समायितवाच्यत्वाभावः वर्तते, लक्षणसम्बन्धः सम्भवति। अत्र अहम् एकमेव सार्थक्यं यत्सामानाधिकदलस्य सार्थक्यम् उक्त्वा विरमामि। तदेव किञ्चिदुक्त्वा यत्सामानाधिकदलानुपादाने अत्र लक्षणे अयमात्मा ज्ञानात् इत्यत्र अव्याप्तिः भवति। साध्यव्यापकताविवेकः यावन्तः अभावः इत्युक्ते अत्र आत्मत्व सामान्याभावलक्षणघटकः भवति। साध्यतावच्छेदकं साध्यं साध्यम् आत्मत्वं, साध्यतावच्छेदकम् आत्मत्वत्वम्, आत्मत्वत्वावच्छेदकरणे आत्मनि विद्यमान वर्तमानः यः अच्यन्ताभावः इत्युक्तौ आत्मत्वापरिहितावानस्य भावः नैव आयाति। अतः साध्याभावः आत्मत्वावलक्षणघटकः जातः। तस्य प्रतियोगिसामानाधिकरण्यं प्रतियोगिधिकरणे आत्मत्व अधिकरणे आत्मनि आत्मत्वाभावः येन केन सम्बन्धः न वर्तते इत्यतः अव्याप्तिः भवति। अतः यत्सामानजलं निवेशनीयं भवति। निवेशयतु ज्ञानाधिकरणे आत्मनि आत्मत्वाभावः न वर्तते, यत्सामानाधिकरणे नास्ति आत्मत्वाभावः लक्षणघटकः नैव भवति, किन्तु घटत्वेन आत्मत्वाभावे लक्षणघटकः भवति, तेन लक्षणसम्बन्धः सम्भवति इति विचारः। इति तत्र जगदीश्याम् उक्तमस्ति। अत्र इयं शङ्का, अत्र वस्तुतः पर्वते गगनाभावः वर्तते, गगनं नास्ति एव, गगनाभावः वर्तते एव। एवञ्च साध्यव्यापकतावच्छेदप्रतिवेदाकाः यावन्तो अभावः इत्युक्ते गगनाभावाभावोऽपि लक्षणघटकः भवति। यतोहि पर्वते गगनाभावाभावीय प्रतियोगितावान्नाच्यभावः नैव याति, गगनाभावस्य तत्र सत्त्वात्। एवञ्च प्रतियोगिता अनवच्छेदप्रतिवेदाकः यावन्तो अभावः इत्युक्ते गगनाभावाभावः, तस्य प्रतियोगिसामानाधिकरणं नास्ति। प्रतियोगिधिकरणे वृत्तित्वं गगनस्य अवृत्तिपदार्थत्वात् वृत्तित्वत्वं नास्ति इति अव्याप्तिर्भवति। एवं सर्वत्र असम्भव सम्भवे अयमात्मा ज्ञानात् इत्यत्र अव्याप्तिकथनं समुचितं नास्ति इति विचारः। एवं नास्ति, तत्र साध्यव्यापकता यावदभावेषु तत्र वृत्तिमत्तं निवेश्यते। वृत्तिमन्तः साध्यव्यापकतावच्छेदप्रतिवेदाकाः वृत्तिमन्तः यावन्तो अभावाः, तदानीं गगनाभावाभावः गगनस्वरूपं वृत्तिमत्तं नास्ति इति लक्षणघटकः नैव भवति। एवञ्च अतः अत्र असम्भवः न सम्भवति इत्यतः नास्ति इत्युक्तौ तद्भवतु नाम उन्निमान् धूमचित्र व्याप्तिः सम्भवति। कथम् इत्युक्तौ एत्वदिकवृत्तित्वं नास्ति, साध्यव्यापकताविवेकाः यावन्तः अभावः इत्युक्ते वन्यभावः लक्षणघटकः भवति। वन्यभावविदिता वह्निः तत्र संयोगसम्बन्धं सत्त्वात् पर्वते सत्त्वात् वन्यभावः लक्षणघटकः भवति। वन्यभावस्य प्रतियोगिसामानाधिकरणं नास्ति एव, अतः प्रतियोगिसामान्यं नास्ति इत्यतः अव्याप्तिरत्रैव भवति। अयमात्मा ज्ञानपर्यन्तं किमर्थं गन्तव्यम् विचारः नास्ति। प्रतियोगिसामानाधिकरणे अत्र सम्बन्धसामान्येन भवति। प्रतियोग्यधिकरणे वन्याधिकरणे अत्र तु सम्बन्धः नोक्तः अस्ति। वन्याधिकरणे पर्वते वन्यभावः अन्यसम्बन्धेन कालिकसम्बन्धेन भवति इत्यतः प्रतियोगिसामानाधिकरणं सङ्गच्छते इत्यतः अत्र अतः अयमात्मा ज्ञान इत्यत्र तु सम्बन्धसामान्येनैव नैव भवितुमर्हति, अतः तदुक्तमस्ति इति उक्तम्। एवं चेदपि अत्र वन्यमान् धूमात् इत्यत्रैव महाप्रलयभेदाभावः। वन्यधिकरणे पर्वते महाप्रलयभेदः वर्तते, वर्तते किल। एवञ्च महाप्रलयभेदाभयप्रतियोगितावान्नाच्यभावः नैव याति। एवञ्च प्रतियोगिता अनवच्छविदिताकाः यावन्तः अभावः महाप्रलयभेदाभावः, तस्य सुविष्टेतुकरणावच्छेदेन सामानाधिकरण्यं प्रतियोगिसामान्यं नास्ति इति अव्याप्तिः सम्भवत्येव। अतः
वन्यमान् धूमादित्यत्र व्याप्तिः सम्भवति इत्युक्तम्। अत्र समाधानम् एवमुच्यते, सुविशिष्टेत्वाधिकरणावच्छेदनं सुविशिष्टेत्वावच्छेदनम् इति वदामः चेत् अत्र महाप्रलयभेदाभावमादाय महाप्रलयत्व विशिष्टहेत्वाधिकरणं नैव भवति, तत्र अव्याप्तिः उक्तं सम्भवति। यदि सुविशिष्टेत्वाधिकरणावच्छेदनं न वदामः चेत् केवलं प्रतियोगिसामानाधिकरणे मात्रं वदामः चेत् अत्र महाप्रलयभेदस्य अधिकरणं महाकालः भवति, तद् महाप्रलयभेदाभावलक्षणं सम्भवति, तद् सामान्यकरणं सम्भवति। परन्तु अयमात्मा ज्ञानादित्यत्र तु सम्बन्धसामान्येनापि नैव सम्भवति इत्यतः तत्र अव्याप्तिरुक्ता अस्ति। एवं भवतु, अत्र एवं कुर्मः, यत्सामानाधिकरणाः हेत्वधिकरणवृत्तयः इति साध्यतावच्छेदिकावच्छेदम् उक्तं किल, द्वितीयदले तु साध्यतावच्छेदिकं वर्तते एव, अतः साध्याधिकरणवृत्तैः इत्येव लक्षणम् उच्यताम्। हेत्वधिकरणवृत्तयः मास्तु साध्याधिकरणवृत्तयः साध्यव्यापकताविदाकाः यावन्तः अभावाः प्रतिसमानाधिकरणाः इत्येव लक्षणम् उच्यताम्। लाघवं वर्तते किल, तदानीमपि अयमात्मा ज्ञानाच्यत्र अव्याप्तिर्नैव भवति। अयमात्मा ज्ञानाच्यत्र पूर्वं किमुक्तमस्ति, यत्सामान्यकरण अभावे आत्मत्वावलक्षणघटकः जातः। अधुना साध्यसामानाधिकरणे वर्तते चेदपि साध्यम् आत्मत्वम्, आत्मत्वाधिकरणे आत्मनि आत्मत्वाभावः येन सम्बन्धः न वर्तते, अतः आत्मत्वलक्षणघटकः नैव भवति। अतः अत्र अव्याप्तिर्न भवत्येव। एवं वक्तुं शक्यते किल, लाघवात् उच्यते सति। एवं सति अस्य लक्षणस्य द्रव्यम् आत्मत्वात् इत्यत्र अव्याप्तिर्भवति। यदि साध्याधिकरण्यं साध्यसामानाधिकरण्यं साध्यसामानाधिकरणाः साध्यव्यापकता यावन्तः अभावः इति वदामः चेत् द्रव्यम् आत्मत्वात् इत्यत्र अव्याप्तिर्भवति। अत्र किं भवति, द्रव्यत्वाधिकरणे महाकाले द्रव्यत्वाभावः वर्तते, द्रव्यत्वाभावः वर्तते, तत्र द्रव्यत्वाभावलक्षणघटकः जातः। तद् सुविष्टिधर्मावच्छेदनं हेत्वधिकरणावच्छेदनं सामानाधिकरण्यं तद् द्रव्यत्वाभाव विशिष्ट हेत्वधिकरणावच्छेदनं महाकाले प्रतिसामानाधिकरणं वर्तते, अव्याप्तिर्भवति। द्रव्य यतोहि द्रव्यत्वाभाव विशिष्ट हेत्वधिकरणं नास्ति, हेतुः आत्मत्वं वर्तते, द्रव्यम् आत्मत्वात् अस्ति, स्वपतेन अभावः स्वीक्रियते, द्रव्यत्वाभाव विशिष्ट आत्मत्वाधिकरणं नास्त्येव, अतः अव्याप्तिर्सम्भवति। अतः द्रव्यं तत्र साध्यसामानाधिकरण्यं न निवेशयामः, तद्भवतु साध्याधिकरणवृत्तं स्वरूपेण निवेश्यताम्, दैशिकविशेषेण साध्याधिकरणवृत्तित्वं निवेश्यताम्। तदानीं पूर्वं तु द्रव्यत्वाधिकरणे महाकाले कालिकसम्बन्धेन द्रव्यत्वाभावः वर्तते, अधुना द्रव्यत्वाधिकरणे स्वरूपसम्बन्धेन द्रव्यत्वाभावः नास्त्येव महाकाले। एवञ्च तदानीं तत्र द्रव्यत्वाभावलक्षणघटकः नैव भवति किल इत्युक्तौ, एवं सति आत्मत्वद्रव्यत्व उभयाभावः आत्मत्वविशिष्टद्रव्यत्वाभावः उभयोः लक्षणघटकं भवति, तदादाय पूर्वोक्तव्याप्तिः भवत्येव। तद्निवारणार्थं किं कर्तव्यमस्ति, तत्र व्यासज्यधर्मानवच्छिन्नत्वं वैशिष्ट्यानवच्छिन्नत्वं लक्षणं निवेशनीयं भवति। ये सर्वं व्यापेक्ष्य लाघवात् यत्सामानाधिकरणमेव उच्यतां, तेनैव अयमात्मा ज्ञान इत्यत्र अव्याप्तिवान् सम्भवे एतादृश बृहदलक्षणं किमर्थं स्वीकर्तव्यं भवति इति विचारः वर्तते। एवमुक्त्वा धन्यवादः। यद्यपि बालाजिवर्याः शिक्षाशास्त्र प्राध्यापकाः तथापि महान्तः नैयायिकाः पूर्वाध्ययनदार्ढ्यात् इदानीमपि सर्वं स्मरन्ति। इदानीं न्यायशास्त्र अध्यापनं न क्रियते चेदपि पूर्वाध्ययनदार्ढ्यात् सर्वं स्मरन्ति। अतः ते इदानीं चतुर्दशलक्षण्यां प्रथमस्वलक्षणमिति विषयमधिकृत्य स्वीयवाक्यार्थं कृतवन्तः, तेभ्यः हार्दं धन्यवादं समर्पयामि। 5 निमेषानन्तरम् इदं सत्रं पुनः समापनसमारोहः आरप्स्यते। सर्वेपि अत्र उपस्थिताः भवेयुः इति प्रार्थना।